त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। राघवस्त्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। राघवस्त्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। राघवस्त्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। राघवस्त्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। राघवस्त्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। राघवस्त्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। राघवस्त्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। राघवस्त्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। राघवस्त्वत्समारम्भात् मयि यत्नपरो भवेत्।